प्रेण संस्थिता नमस्तस्यै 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 नमो नमः। अद्य अत्र छन्दशिक्षण वर्गे सर्वेषां स्वागतं वर्तते। संस्कृत भारती दक्षिण आसाम प्रान्तः अत्र इदानीं पूर्वं मन्त्रोच्चारणवर्गस्य आरम्भम् अकरोत्। इदानीं अद्य आरभ्य 17 दिनाङ्कपर्यन्तं छन्दशिक्षणवर्गस्य आयोजनं करोति। अस्मिन् वर्गे भवतां सर्वेषाम् आभासीयमाध्यमेन शब्दसुमनोभिः स्वागतं व्याहरामि। यत्किमपि कार्यं भवतु वयं मङ्गलं कुर्मः। अतः मङ्गलाचरणाय अहं पूर्णिमा देवनाथ अत्र सूचयामि। पूर्णिमा मङ्गलाचरणं करोतु। ध्वनिः आयाति? हा, ध्वनिः श्रूयते, वदतु। उच्चैरस्यति मन्दतामरसताम् जाग्रत्कलङ्कैरवा ध्वंसं हस्तयते च यासु मनसा उल्लासिनी मानसे दृष्टोद्यन्मदनासनार्चिरमला लोकत्रयी दर्शिका सा नेत्रत्रितयोर्वखण्डपरशोः वाग्देवता दिव्यतु वाग्देवता दिव्यतु। धन्यवादः। धन्यवादः पूर्णिमा। इदानीं यद् मङ्गलम् अस्माभिः श्रुतमस्ति तदपि छन्दसि एव वर्तते। वस्तुतः संस्कृतसाहित्ये छन्दसाम् अतीव महत्त्वं वर्तते। तत्र वैदिकसाहित्यं भवतु अथवा लौकिकसाहित्यं भवतु, छन्दांसि तु आवश्यकानि एव। यतोहि तेन अस्माकं सर्वेषां मनसि श्लोकः वा भवतु अथवा स्तोत्रं वा भवतु, तस्य गायनं कर्तुम् उत्साहः वर्धते। छन्दांसि यदि गीयन्ते तर्हि तद् कर्णमधुरं भवति, जनाकर्षकं च भवति। तस्मादेव अत्र दक्षिण आसाम प्रान्तेन एवं चिन्तितं संस्कृत भारती द्वारा यद् एतादृश छन्दसां यदि सर्वेषां ज्ञानं भवति तर्हि संस्कृतं प्रति जनानाम् इतोपि आकर्षणं भविष्यति। अपि च जनाः अत्र स्तोत्रादिकं योग्यरूपेण गातुं शक्नुवन्ति। ये छात्राः सन्ति ते अपि अस्माकं साहित्ये ये श्लोकाः सन्ति तेषामपि गायनम् उत्तमतया कर्तुं शक्नुवन्ति। तस्य मार्गदर्शनम् अत्र देयम् इति विचिन्त्य एव एतादृशवर्गस्य आयोजनम् अस्ति। आरम्भात् पूर्वं वयं ध्येयमन्त्रं वदामः। अतः अहम् अनामिकाम् अत्र सूचयामि यत् ध्येयमन्त्रस्य गायनं करोतु इति। अनामिका। आम्। ध्येयमन्त्र। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रचाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। नमो नमः। धन्यवादः अनामिका। अस्मिन् छन्दशिक्षणवर्गे अधुना ये अस्माकं मार्गदर्शनं कर्तुं समागताः सन्ति तत्र मुख्यातिथिरूपेण विराजते
माननीयाः डॉक्टर रंजित कुमार तिवारी वर्याः। ईशान्य क्षेत्रस्य संस्कृत भारती ईशान्य क्षेत्रम् अत्रत्य क्षेत्र संयोजक रूपेण इदानीं कार्यं निर्वहति महोदयः। तथैव वैयक्तिक रूपेण कुमार भास्कर वर्म संस्कृत पुरातन अध्ययन विश्वविद्यालय नलबाड़ी इत्यत्र सर्वदर्शन विभागस्य विभागाध्यक्ष रूपेण कार्यं वहति। तेन सह परीक्षा नियंत्रकश्च विद्यते महोदयः। महोदयानां सर्वदा अस्माकं कृते मार्गदर्शनं लभते। वयं कथं कार्यं कुर्मः, कथं कार्यम् अग्रे नयामः, अस्मिन् विषये अपि महोदयाः सर्वदा प्रेरयन्ति अस्मान्। अस्मिन् कार्यक्रमे महोदयानाम् अहं स्वागतं विदधामि। ततश्च सारस्वतातिथिरूपेण अत्र विलसति डॉक्टर विश्वबंधु वर्यः। महोदयः त्रिपुरा केन्द्रीय विश्वविद्यालयस्य संस्कृत विभागे सह प्राध्यापकत्वेन कार्यं करोति। तथैव स्वदेशी जागरण मंचः इति कश्चित् मंचः वर्तते। तत्र त्रिपुरा प्रान्तस्य प्रान्तकार्यालय प्रमुखत्वेन अपि कार्यं विदधाति। एतेषाम् अपि मार्गदर्शनं वयम् इदानीम् अत्र शृणुमः एव, तेषां लभते। यथा यथा अस्माकं कृते आवश्यकम् एते अपि अस्मान् आगत्य प्रेरयन्ति, मार्गं च प्रदर्शयन्ति। तेषामपि आभासीय माध्यमेन अहं संस्कृत भारती दक्षिण आसाम प्रान्तपक्षतः अत्र स्वागतं करोमि। अस्य छन्दस् शिक्षण वर्गस्य प्रशिक्षकरूपेण अत्र समुपस्थितः वर्तते केन्द्रीय संस्कृत विश्वविद्यालय एकलव्य परिसरः अगरतला इत्यत्र साहित्य विद्याशाखायां सहायकाचार्य रूपेण विराजमानः डॉक्टर जितेन्द्र तिवारी वर्यः। अयमेव अद्य आरभ्य 17 दिनाङ्कपर्यन्तम् अस्य वर्गस्य सञ्चालनं करिष्यति। महोदयः अत्र छन्दसां निपुणः वर्तते। तेषां निपुणत्वं वयम् अत्र इदानीं पश्यामः। कथम् अत्र राग लयः इति लयबद्धता श्लोकानां वर्तते। वस्तुतः अत्र 7 दिनेषु सर्वेषां छन्दसां तु पाठनं कठिनमेव। तथापि 7 दिनेषु यावन्तः अस्माकम् अत्र उपयुक्ताः यावन्ति उपयुक्तानि छन्दांसि वर्तन्ते तेषां महोदयः पाठनम् अत्र करिष्यति। अपि च वयं सर्वे तस्य लाभं स्वीकुर्मः, लाभान्विताश्च भवामः। अतः अस्मिन् उद्घाटन कार्यक्रमे अधुना विराजमानः मुख्यातिथिरूपेण महोदयः डॉक्टर रंजित कुमारी वर्यः। महोदयं निवेदयामि यत् कृपया अस्माकम् अत्र उपस्थितानां समेषां मार्गदर्शनं करोतु। रंजित कुमार तिवारी महोदयः। नमो नमः। धन्यवाद भगिनी। संस्कृत भारती श्रूयते वा? श्रूयते संस्कृत भारती दक्षिणसम प्रांत द्वारा आयोजितेस्मिन् छन्दस शिक्षण वर्गस्य उद्घाटन कार्यक्रमे आभासीय पटले विराजमानः सारस्वतातिथिः त्रिपुरा विश्वविद्यालयस्य सह प्राध्यापकः माननीय डॉक्टर विश्वबंधु महोदयः, शिक्षण वर्गस्य प्रशिक्षकः केन्द्रीय संस्कृत विश्वविद्यालयस्य एकलव्य परिसरस्य साहित्य विभागे प्राध्यापकः डॉक्टर जितेन्द्र तिवारी महोदयः, संस्कृत भारती दक्षिण असम प्रान्तस्य अध्यक्षः माननीय श्री तपोमय भट्टाचार्य महोदयः, प्रांत मंत्री श्री गौतम चक्रवर्ती वर्यः, सहमंत्री डॉक्टर अपूर्व शर्मा जी, अन्य प्रशिक्षार्थिनः, संस्कृत भारत्याः कार्यकर्ता बान्धवाः, भवतां सर्वेषां कृते मम सादरं नमस्कारः।
वस्तुतः बहु हर्षस्य विषयमेतत् यत् संस्कृत भारती दक्षिणसमप्रान्तस्य उद्योगेन संस्कृतस्य प्रचार प्रसार संस्कृत संभाषण कार्यक्रमेण सह शास्त्र शिक्षण कार्यक्रमस्य शंखनादः कृतः अस्ति। सद्य एव मंत्रोच्चारण कार्य प्रशिक्षणस्य कार्यक्रमः जातः। इदानीं छंद शिक्षण वर्गः अद्भुतः कार्यक्रमः, प्रशंसनीयः भवतां कार्यक्रमः अस्ति। भवतां यत् अस्माकं संगठनस्य कार्यकरण पद्धति कार्ये जा उत्साहः अस्ति, स उत्साहः अभिनन्दनीयः वर्तते। भवतां कार्यक्रमाणां चयनमपि श्लाघनीयं वर्तते। सरल संस्कृत संभाषणतः शास्त्र शिक्षण पर्यन्तम् अस्माकं संगठनस्य उद्देश्यम् अस्ति। अस्माकं संस्कृत भारत्याः कार्यम् अस्ति। भवन्तः सर्वे एव एकीभूय संस्कृत भारती संगठनम् अग्रे गच्छति इति वयं पश्यन्तः स्मः। अत्र विशेष योगदानं कार्यक्रमाणां चयन विषये, कार्यक्रम संचालन विषये वयं लक्ष्यं कुर्वन्तः स्मः यत् केन्द्रीय संस्कृत विश्वविद्यालयस्य एकलव्य परिसरस्य ये मान्याः शिक्षकाः यथा मंजुषा भगिनी अस्ति, अपूर्व शर्मा महोदय अस्ति, जितेन्द्र महोदय अस्ति, भवन्तः संस्कृतस्य प्रचार प्रसार निमित्तम् अत्यंत कटिबद्धं भूय अस्माकं संगठनस्य कार्यम् अग्रे स्वीकुर्वन्तः सन्ति। तदर्थं संस्कृत भारती कार्यकर्तृत्वेन पुनश्च शिक्षकत्वेन यत् मार्गदर्शनं भवन्तः समग्र प्रान्तस्य निमित्तं, समग्र क्षेत्रस्य निमित्तं कुर्वन्तः सन्ति, तदर्थं भवतां कृते विशेष अभिनन्दनं, विशेष नमस्काराञ्जलिम् अहं समर्पयामि। अद्यतन कार्यक्रमः छंद शिक्षण वर्गः। छन्दः वेदांगेषु एकः अंगः, वेदांगेषु एकम् अंगमस्ति। तत्र गायत्री, अनुष्टुप्, त्रिष्टुप्, बृहति आदि छन्दानां ज्ञानार्थं छन्दशास्त्रस्य उपयोगिता भवति। प्रत्येक छन्दस्य कति पादाः भवन्ति, ह्रस्व दीर्घादि अक्षराणि प्रत्येकस्मिन् पादे भवितव्यानि इत्यादि विषयेषु माननीय जितेन्द्र तिवारी महोदयेन प्रशिक्षणं दीयते, कार्यते। छन्द वेदानाम् आवरणं भवति। छन्दः नियताक्षरम् इति। छन्द शिक्षणस्य उद्देश्यं वैदिक मंत्राणां, लौकिक श्लोकानां समुचित पाठस्य सुरक्षापि भवति। तदर्थं भवन्तः सर्वे मिलित्वा एतादृश एक उत्तम प्रशिक्षणस्य व्यवस्था कृतवन्तः सन्ति। तत्र उत्तम प्रशिक्षकस्य अपि व्यवस्था भवन्तः कृतवन्तः सन्ति। तदर्थमपि भवतां कृते अभिनन्दनम् अहं ज्ञापयामि। भवतां कार्यकरण शैली द्वारा एव अस्माकं समग्रे भारते अस्माकं प्रान्तस्य कार्यं
अग्रे भविष्यति अस्माकं प्रान्त संस्कृत भारती दक्षिणसम प्रान्त अग्रे भविष्यति इति विचिन्त्य भवन्तः कार्यं कुर्वन्तः सन्ति। तदर्थं पुनः भवतां कृते अभिनन्दनानि विज्ञाप्य अधिकं वक्तुं न इच्छामि। कारणं प्रशिक्षणवर्गस्य उद्घाटनमेव। प्रशिक्षणे ये प्रशिक्षकाः भवन्ति तेषां वचनानि एव मुख्यानि भवन्ति। अतएव पुनः नमस्कारं विज्ञापयामि। धन्यवादः। नमस्कारः। धन्यवादः महोदय। छन्दः पादौ तु वेदस्य इति सर्वश्रुतमेव अस्ति। तदनु महोदयैः अस्माकं कृते मार्गदर्शनं कृतम्, अतः अहं तेभ्यः धन्यवादान् वितनोमि। ततश्च अत्र विराजमानाः सन्ति सारस्वतातिथिरूपेण माननीयाः सन्माननीयाः डॉक्टर विश्वबन्धुवर्याः। अहं तान् सप्रश्रयं निवेदये यत् स्वकीय उद्बोधनेन अस्मान् उपकरोतु इति। आदरणीयाः डॉक्टर विश्वबन्धुवर्याः। जी, सर्वान् सादरम् अभिवादये। मम ध्वनि श्रूयमाना अस्ति मान्य? श्रूयते श्रूयते महोदय। जी, धन्योऽस्मि। सर्वादौ मम अग्रज रंजीत तिवारी वर्य, जितेंद्र तिवारी वर्य, नयन ज्योति वर्य, विक्रम विश्वास वर्य, दक्षिण असम प्रान्तस्य प्रान्ताध्यक्ष वर्य, प्रान्त मंत्री वर्य, प्रान्त सह मंत्री वर्य, एतान् सर्वान् सादरम् अभिवादये। संचालक वर्यान् अपि सादरम् अभिवादये। अस्य कार्यशालायाः विषयः अस्ति छन्द शिक्षण वर्गः। यथा मम कृते निर्देशः अभवत् छन्दसाम् आदाय किञ्चित् वक्तव्यमस्ति, तु तदेव अनुपालये अहम्। यथा रंजीत तिवारी वर्येण महाभागेन सांगठनिकी पृष्ठभूमि उपस्थिता कृता, तस्य एव परिप्रेक्ष्ये अहम् अस्य वर्गस्य कृते शैक्षणिकी या पृष्ठभूमि अस्ति ताम् आदाय किञ्चित् वदिष्यामि। यथा छन्दसां शिक्षण वर्गः अयम् अस्ति, सर्वप्रथमं तावत् अस्माभिः इत्थं श्रूयते, मा निशात् प्रतिष्ठां त्वाम् अगमः शाश्वती समा, यत् क्रौञ्च मिथुनादेकम् अवधिः काममोहितम् इति वाल्मीकि रामायणस्य श्लोकांशः अयं श्लोकः अस्ति। अस्य श्लोकस्य विश्रुतिः अस्मात् कारणात् अस्ति, यतो हि इत्थं श्रूयते, अनेन एव श्लोकेन सर्वादौ लौकिक छन्दसाम् आविर्भूति जाता। लौकिक छन्दसाम् आविर्भूति यथा रंजीत तिवारी जी वर्येण पूर्वमेव प्रतिपादितं, वैदिक छन्दांसि तु पूर्वाणि अभवन्, अनेन तु लौकिक छन्दसाम् आविर्भूति जाता। लौकिक छन्दसाम् इति उच्यते पादक्षर गणना अनुसारिणी छंद व्यवस्था पूर्वं तु स्थापिता आसीत् वैदिक वाङ्मये, परञ्च गति यति विराम लय इयं व्यवस्था अस्मात् श्लोकात् परं स्थापिता अभूत् संस्कृत साहित्ये। गति यति लय विराम व्यवस्थया अनया एव संस्कृत भाषायां माधुर्यम् आगच्छति। संस्कृत भाषायां माधुर्येणेव संस्कृत भाषा परमपिता परमात्मनः कलारूपत्वेन सर्वैः मान्यते। तु तस्मात् छन्दसाम् अध्ययनं सर्वस्य कृते, सर्वस्य भारतीयस्य कृते, संस्कृत अधीतीनां कृते तु आवश्यकम् एव अध्ययनमस्ति एतस्य। अहं तु वदामि सर्वेषामेव भारतीयजनानां कृते एतस्य अध्ययनं परमम् अपेक्षितम् अस्ति। यतो हि अस्माकं भारतवर्षस्य या मौलिकी अवधारणा अस्ति परब्रह्मणः
कलारूपायाः सा कलारूपायाः अवधारणा छन्दसाम् अध्ययनेन एव अस्माकं बोधावगमे भवितुं शक्यते, नो चेत् न। इत्थं छन्दसाम् अध्ययनेन नामात्रं केवलं माधुर्यस्य अभिव्यक्ति भवति, छन्दशास्त्रस्य गवेषणा इतोपि उपकारिणी भवति। ऋग्वेदः यस्तु सम्पूर्णस्य विश्वस्य आदितमः ग्रन्थः अस्ति, तस्य ग्रन्थस्य यः कवितांशः अस्ति, काव्यांशः अस्ति, तस्य मूलपाठस्य पुनरुद्धारः छन्दोभ्यः विना भवितुं न शक्यते। इत्थमेव अस्माकं संस्कृत वाङ्मयस्य ये ग्रन्थाः सन्ति, तेषु ग्रन्थेषु लिपिकाराणां सामान्य प्रमादजन्य जे लोप आगम विकल्पात्मक दुष्ट पाठाः सन्ति, तेषाम् अपि निरूपणं छन्दसाम् अध्ययनेन एव भवति। इत्थं छन्दशास्त्रं स्वार्थसाधकं भवति, एकं पृथकं शास्त्रम् अस्ति। इतोपि छन्दसां ये नियमाः सन्ति, ते नियमाः मात्रं विशेषज्ञ प्रतिपादन निर्भराः न सन्ति। यः कोऽपि श्रवणकुशलः भवति, संस्कृत पाठकः भवति, सः कविता श्रवणेन एव ज्ञातुं शक्नोति का कविता अस्ति, का च अकविता अस्ति, कुत्र च कविता भङ्गा अस्ति। तो तस्मात् छन्दसाम् अध्ययनं सर्वेषां कृते उपकारी अस्ति। यत्र कुत्रचित् अपि काव्यं भवति, तत्र छन्दः भवति। तस्मादेव कात्यायन मुनि द्वारा ऋक् सर्वानुक्तं मन्याम् एतदुक्तमस्ति यद् अक्षर परिमाणं तत् छन्दः। अर्थात कवितायाम् अक्षर परिमाणं भवति, नियत अक्षरेषु तात्पर्यस्य अभिव्यक्ति भवति, तो तत् परिमाणं छन्दशास्त्रेण एव आगच्छति। कविवाचः नियामक तत्त्वस्य ज्ञानं कवे तात्पर्येण साक्षात् संबध्यते। यदा अस्माकं अवज्ञानं, यदा अस्माकं अवज्ञप्ति भवति कि कथं छन्दसां नियामक तत्त्वम् अस्ति, तो तेन सार्धं कवि कस्मात् एभि पदैः एव स्वतात्पर्यम् अभिव्यनक्ति, एतस्यापि अभिज्ञानम् अस्माकं कृते भवति। तद् यथा वंशस्थ छन्दस्य एकम् उदाहरणम् अहं प्रस्तौमि। नैषधचरितस्य प्रथमः श्लोकः अस्ति, निपीय यस्य क्षितिरक्षिणः कथां तथा त्रियन्ते न बुधाः सुधामपि। अस्मिन् श्लोके वंशस्थ छन्दः अस्ति। कवि द्वारा एतानि एव पदानि कस्मात् उपयुक्तानि, निपीय स्थाने अन्यस्य पदस्य प्रयोगः कविना कस्मात् न विदत्ता। इतोपि नलः सिच्छत्रित कीर्तिमण्डलः अस्मिन् अंशे सिद्ध स्थाने शुक्ल शब्दस्य प्रयोगः कस्मात् न कृतः। एतस्य सर्वस्य ज्ञानं छन्दशास्त्रस्य ज्ञानेनैव भवति। तस्मात् छन्दशास्त्रं संस्कृत वाङ्मयस्य विशेष ज्ञानार्थं
बहु अपेक्षितमस्ति। एतदेव मनसि निधाय संस्कृत भारती दक्षिण असम प्रांत द्वारा छंद शास्त्र विषयक अयं वर्गः सुनियोजितः कृतः। तदर्थं सम्पूर्णः अपि दक्षिण प्रान्तः श्लाघनीयः अस्ति। इयं कार्यशाला नामात्रं स्नातकोत्तर स्नातक कक्षायाः छात्राणां कृते उपयोगिनी अस्ति, पितु ये तु संस्कृतस्य गवेषकाः सन्ति, शोधार्थिनः सन्ति, तेषां कृते तु महती उपयोगिनी अस्ति। इतोपि संस्कृते येषाम् अभिरुचिः अस्ति, सामान्य पाठकाः ये सन्ति, संस्कृत अनुरागिनः समाजे ये सन्ति, तेषां कृते तु महती उपयोगिनी अस्ति। कस्मात् संस्कृते माधुर्यम् अवतिष्ठते, एतस्य अवज्ञप्ति अनया कार्यशालया भविष्यति। जितेन्द्र तिवारी जी वर्यः परिनिष्ठित वाचा एतत् सर्वं स्फुटीकरिष्यति। अहम् एतत् उक्त्वा स्ववाणीं विरमामि। सर्वान् च सादरम् अभिवादये। प्रस्तुतम्। धन्यवादः महोदयः। संस्कृत साहित्ये छन्दसां महत्त्वं कीदृशम् इति अधुनैव विद्वद्भिः डॉक्टर विश्वबन्धु वर्यैः स्ववचोभिः समुपपादितम्। तस्मात् तेभ्यः धन्यवाद वचांसि आविष्करोमि। अधुना अधिककालम् अत्र न यापयामि, यतोहि भवन्तः सर्वे समुत्सुकाः सन्ति अत्र छन्दसां प्रशिक्षणम् आदातुं स्वीकर्तुं वा। तस्मात् आभासीय माध्यमेन ये केऽपि अत्र प्रशिक्षणं स्वीकर्तुं समागताः सन्ति, छन्दांसि पठिष्यन्ति, तेषां सर्वेषां कृते शुभकामनाः अहं प्रददामि तथा च अभिनन्दनम् अपि करोमि। अत्र समुपस्थिताः सर्वे अस्माकं ज्येष्ठाः संस्कृत भारत्याः दक्षिण आसाम प्रान्तस्य ये अधिकारिणः सन्ति, कार्यकर्तारः सन्ति, तेषामपि अहम् अत्र स्वागतं करोमि। अपि च पुनरेकवारं सर्वेषाम् उपस्थितानां स्वागतं व्यधाय अत्र अस्माकं माननीयाः ये प्रशिक्षकरूपेण उपस्थिताः सन्ति डॉक्टर जितेन्द्र तिवारी वर्याः, तेषां कृते निवेदनं करोमि, कृपया अधुना वर्गस्य आरम्भं करोतु इति। आदरणीयः डॉक्टर जितेन्द्र तिवारी महोदयाः। धन्यवादः महोदयाः। ॐ नीलाम्बुजश्यामलकोमलाङ्गम् सीतासमारोपितवामभागम् पाणौ महासायकचारुचापम् नमामि रामं रघुवंशनाथम्। सर्वेभ्यो नमस्कारः। अत्र समुपस्थिताः ये अद्यतनीयाः विशिष्टातिथयः तथा च प्रबोधकाः आसन्, तान् सर्वान् प्रणम्य तथा च अन्ये ये प्रतिभागिनः सन्ति तान् सर्वान् शुभकामनाः प्रदाय अद्यतनीयं सत्रम् आरभामहे। श्रूयते वा ध्वनिः? हाँ, अस्तु अस्तु। अत्र प्रायः सर्वे समुपस्थिताः छन्दशास्त्रम् अधीतुं, छन्दांसि अधीतुम् अत्र समुपस्थिताः ऑनलाइन माध्यमेन सर्वेषां छात्राणां तथा च ये अधीतुं समुत्सुकाः सन्ति तेषां समेषाम् अहं स्वागतं विदधामि तथा च निवेदयामि यत् किम् एवं प्रकारेण पैड इत्यादिकं कापी पेन इत्यादिकं सर्वं संस्थाप्य एव
पठन्ति चेत् समीचीनं भविष्यति। लिखन्तु अपि। अहम् एकं PDF शेर् करोमि। वस्तुतः मोबाइल PDF एकम् अहं WhatsApp समूहे प्रेषयामि चेत् तेन माध्यमेन अद्य किञ्चित् नाम प्रस्तावनारूपेण किञ्चित् अवलोकयामः। तदनन्तरं श्वः छन्दविषये यानि छन्दांसि स्वीकृतानि चितानि सन्ति तानि वयं पठामः। समूहे एकं PDF प्रेषितम् इदमिदानीमेव। तं किञ्चित् अवलोकन। वस्तुतः तत्र प्रास्ताविकम् अस्ति। यत् प्रास्ताविकम् आदरणीयाः तिवारीवर्याः तथा च विश्वबन्धुवर्याः तत् प्रास्ताविकं वस्तुतः उक्तमेव, परञ्च तथापि किञ्चित् अहं निवेदयामि। वस्तुतः छन्दशास्त्रं छन्दः वेदस्य पंचमांगं वर्तते। तथा च अत्र छन्दः पादौ तु वेदस्य सर्वं श्रुतमेव। छन्दः इत्येतस्य पदस्य व्युत्पत्तिः छन्दयति, छन्दो वा छन्दयति, आह्लादयति, छन्दते अनेन इति छन्दः इत्यादिकं सर्वं वस्तुतः पुनः उद्भवः छन्दसूत्रं, छन्दः सूत्रं पिंगलाचार्य कृतं। जो पिंगलाचार्य थे उनके द्वारा छंदस सूत्रम इस नाम के पुस्तक से सबसे पहला उद्भव हुआ था। फिर उसके बाद विकास आदरणीय विश्वबंधु जी ने बताया है आप लोगों को। तथा पुनः छंदोहीनो न शब्दोस्ति न छंदः शब्दवर्जितम् भरत मुनिना नाट्यशास्त्रे प्रयुक्तम्। छंदोहीनः न शब्दोस्ति न छंदः शब्दवर्जितम् छंदो भूतमिदं सर्वं वाङ्मयं स्याद् विजानतः। अर्थात जो संपूर्ण वाङ्मय है वो छंद के साथ में है, छंद के बिना नहीं है। जो रामायण महाभारत जहाँ से आरंभ हुआ वो छंद के साथ ही है। फिर पुनः छंदांसी वस्तुतः वैदिक छंदांसी, पुनः लौकिक छंदांसी, तथा च शोकः श्लोकत्वमागतः इतः लौकिक छंदसाम् उत्पत्तिः जाता। इदमेव नाम दृष्टान्तं। तथा च अस्य व्याख्या वस्तुतः अस्माकं विश्वबन्धुवर्याः कृता एव। मानिषाद प्रतिष्ठां त्वमगमः शाश्वती शमाः यत्क्रौञ्च मिथुनादेकम् अवधीः काममोहितम्। इतः एव नाम पद्य रचना या पद्यम इतः एव समुद्भूतम् चेत् प्रास्ताविकम् इतोपि न उच्यते। छंद शास्त्रे नाम छंदांसि वयं कथम जो ये म्यूट कर लेंगे, जो ऐसे खोलने से थोड़ा अच्छा नहीं रहता है, ऑडियो आपको सुनाई देता है, तो म्यूट कर लेंगे तो अच्छा रहेगा। तो ये श्लोक यहाँ से गुरु लघु व्यवस्था नाम कथम वयं ज्ञास्यामः यद अत्र अस्मिन् पद्ये इदं छन्दः इदं वृत्तं वर्तते इति कथं ज्ञास्यामः चेत् अत्र एकः श्लोकः दत्तः अस्ति। सानुस्वारो विसर्गान्तो दीर्घो युक्तपरश्चयः वापादान्ते त्वसौ वक्रो ज्ञेयोऽन्यो मात्रिको ऋजुः इति अयं श्लोकः वर्तते गुरुलघु व्यवस्थायाः।
बिना गुरु लघु के ज्ञान के हम छंद शास्त्र में आगे नहीं बढ़ सकते हैं। श्लोकों में कैसे छंद समझना है उदाहरण के साथ में आगे हम समझेंगे, लेकिन गुरु लघु का ज्ञान आवश्यक है। तो क्या कहते हैं, अनुस्वारेण युक्ताः यथा अम कम खम इत्यादयः, विसर्गान्ताः यथा अह कह खः इत्यादयः, दीर्घाः यथा आ ई उ इत्यादयः। अत्र दीर्घग्रहणं प्लुतस्यापि उपलक्षणं वर्तते। नाम अनुस्वारेण युक्ताः ये वर्णाः भवन्ति, अक्षराः भवन्ति, नाम यथा रामं गणेशं विद्यालयम् इयं वर्तते। वस्तुतः विद्यालयम् अत्र यकारः वस्तुतः नाम ह्रस्वः वर्तते, तथापि किं सानुस्वारः यकारः वर्तते, अतएव सोऽपि दीर्घत्वेन नाम अनुस्वारेण युक्तः यः अक्षरः भविष्यति सः वस्तुतः दीर्घत्वेन गुरुत्वेन स्वीक्रियते। तथैव अम कम खम इत्यादयः एते नाम ये अक्षराः ये वर्णाः सानुस्वाराः भविष्यन्ति, ते सर्वे वर्णाः ते सर्वे अक्षराः दीर्घत्वेन नाम किं यथा एस् अस्माभिः स्थाप्यते एस् चिह्नं, तत् गुरोः चिह्नं भवति एस्। पुनः विसर्गान्ताः ये अक्षराः भवन्ति, नाम रामः, श्यामः, गणेशः, दिनेशः, विद्यालयः, नाम ये ह्रस्ववर्णः अस्ति, तत्र यदि विसर्गः वर्तते सोऽपि नाम दीर्घत्वेन गुरुत्वेन तस्य गणना भविष्यति। पुनः आ ई उ इत्यादयः ये वर्णाः सन्ति ते सर्वे तु दीर्घत्वेन भवन्त्येव वस्तुतः। पुनः संयोगपरकाः ह्रस्ववर्णाः नाम संयुक्ताः वर्णाः ये भवन्ति, तेऽपि वस्तुतः संयुक्तवर्णस्य आदिमः वर्णः यः भवति सः दीर्घत्वेन गुरुत्वेन स्वीक्रियते। यथा शब्दः, शब्दः इति अस्माभिः उच्चार्यते शब्द। तो शब्द में जो श है, शब्द में जो श है आदि वर्ण है, पहला वर्ण है श, वह वस्तुतः दीर्घ माना जाएगा, गुरु माना जाएगा, है ना। क्यों माना जाएगा? क्योंकि आगे उसके संयुक्त अक्षर है द। शब्द, शब्द, कृष्ण, कृष्ण में विष्णु जो है वस्तुतः वी ह्रस्व है, लघु है, फिर भी उसको गुरु माना जाएगा। इसको आप लोग ध्यान से थोड़ा श्रवण करेंगे तभी समझ में आएगा। प्रैक्टिकल हम देखेंगे उदाहरण में, लेकिन अच्छे से थोड़ा समझ लेंगे तो अच्छा रहेगा। नहीं तो फिर वहां आपको ह्रस्व गुरु जब आप व्यवस्था बनाएंगे तो वहां पर मतलब व्यवस्था लगा नाम क्या नाम है, चिन्ह लगाने में ही गलती हो जाती है, तो वहां पर दिक्कत हो सकती है। इसलिए जो संयुक्त वर्ण होते हैं उनके पहले वाला जो वर्ण है वह वस्तुतः दीर्घ माना जाता है, गुरु माना जाता है। संयोग परकाः ह्रस्व वर्णाः इत्यादयः स्थिताः रि ई इत्यादयः वर्णाः च एते सर्वे गुरुवः भवन्ति। नाम अच वर्णाः ये भवन्ति, नाम ए ओ ऐ औ तथा च रि लृ एते वर्णाः नाम प्रायः नित्यमेव गुरुवः भवन्ति, नाम दीर्घत्वेन एव स्वीक्रियन्ते एते वर्णाः। हम इन सब वर्णों को हमेशा ही गुरु के रूप में देखते हैं, गुरु ही इनको मानना चाहिए। फिर आगे है विसर्गान्तः इति कथनं जिह्वा वा पादान्ते त्वसौ वक्रो ज्ञेयोऽन्यो मात्रिको ऋजुः। वा पादान्ते, पादान्ते क्यों कहा?
पाद के अंत में नाम चरणान्ते एकस्मिन् पद्ये वस्तुतः चत्वारि चरणानि चत्वारः पादाः भवन्ति। रि लृ अपि गुरुः वा वस्तुतः रि यदा दीर्घः भवति तदा गुरुः भवति, लृ यदि दीर्घः भवति तदा एव गुरुः भवति, है ना। वयं तत्र उदाहरणे एकं वारं पश्यामः, यदा उदाहरणं प्रदर्शयामः तस्मिन् काले वदामः। पादान्ते नाम पादस्य अन्ते यदि ह्रस्वः वर्णः भवति सः विकल्पत्वेन दीर्घः भवति, नाम दीर्घः भवितुमपि शक्नोति, तथा च यदि दीर्घः अस्ति चेत् चिन्ता नास्ति, परञ्च यदि ह्रस्ववर्णः अस्ति, यदि चरणस्य अन्ते अस्ति ह्रस्ववर्णः चेत् विकल्पत्वेन तं वयं गुरुं स्वीकुर्मः, नाम दीर्घं स्वीकुर्मः, तदा एव छन्दसः पूर्तिः भवति। तथैव किमस्ति संयोगपरकाः युक्त वृत्तरत्नाकर सामान्यमस्ति। पुनः चिह्न विचारः वस्तुतः अत्र ये नूतनाः भविष्यन्ति नाम कदापि छन्दं नाम छन्दः न श्रुतः न दृष्टः ते प्रायः न ज्ञास्यन्ति। वस्तुतः फ्रंट कैमरा अस्ति, अतएव विपर्यस्तम उल्टा दिखाई देगा, इसलिए इसमें भी नहीं बना सकते हैं। जो एस है वो क्या नाम है, जो एस है इसमें तो कोई दिक्कत नहीं है। जो एस और ये जो है गुरु है ना, और ये जो है लघु है ना। इसमें देखेंगे कुछ, यदि इसका कुछ समाधान निकलेगा नहीं तो फिर पीपीटी से ही स्क्रीन शेयर करके कुछ बनाएंगे, बताएंगे जैसा भी होगा। तो गुरु लघु जो है वक्र रेखा गुरोश्चिह्नं सरला तु लघोस्तथा अत्र श्लोकः वर्तते गुरोरेको गकारस्तु लकारो लघुरेककः। वस्तुतः जो छंद के वृत्त रत्नाकर और छंदो मंजरी ये जो ग्रंथ हैं, इन सब में जो लक्षण दिया हुआ है, उन लक्षणों में लघु के लिए ल और गुरु के लिए ग ऐसा अक्षर प्रयुक्त किया जाता है। वह चाहे कोई भी ये छंद जब हम देखेंगे, जैसे किसी छंद का लक्षण यदि हम देखते हैं, जैसे कि स्यादिंद्र वज्रा यदि तौ जगौ गह गह, ग मतलब यहाँ गुरु है, यदि ल आएगा तो लघु। तो गुरु लघु जो है, इस प्रकार के जो एकदम नए छात्र हैं उनको समझ में नहीं आएगा गुरु किसको कहते हैं, लघु किसको कहते हैं। जो एस होता है उसको हम लोग गुरु बोलते हैं, और जो लघु होता है उसको आई। इस प्रकार के चिन्ह बताए जाते हैं। फिर उसके बाद जो है गण व्यवस्था में फिर आगे आता है सूत्र जो है यमाता राजभान सलगा सलगाः वा, है ना। यदि समासं कुर्मः चेत् बहुवचने, है ना, बहुवचनं भविष्यति चेत् यमाता राजभान सलगाः इति चेत् अत्र नाम वस्तुतः अष्टौ गणाः भवन्ति। यगणः तगणः पीडीएफ यद्दत्तमस्ति तत्र सर्वं निर्दिष्टमस्ति, एकं वारं पश्यन्तु भवन्तः। यगणः तगणः जगणः नगणः मगणः रगणः भगणः सगणः, तस्य चिह्नानि अपि यमाता, यकारः लघु अस्ति, मा दीर्घः अस्ति, ता दीर्घः अस्ति चेत् आदि लघुः यगणः भविष्यति, आदि लघुः यगणः भविष्यति। पुनश्च आदि लघुः अन्त लघुः तगणः भविष्यति। एवं प्रकारेण भवितुं शक्नोति। अत्र एकं वारं पश्यन्ति चेत् अवश्यं ज्ञास्यन्ति। अत्रैव नाम कष्टं भवति। ये
छात्राः सन्ति तेषां कृते शिक्षणार्थिनः सन्ति शिक्षार्थिनः सन्ति वा तेषां कृते अत्रैव वस्तुतः कष्टं कुत्र यदा वयं श्लोके उदाहरणे पश्यामः तदा तत् कष्टम् अनुभूयते चेत् वस्तुतः यः नाम गण संदर्भे अयं श्लोकः नाम छन्दो मंजर्याः प्रायः वर्तते न जाने कुत्रत्यः वर्तते अयं श्लोकः मस्त्रि गुरुस्त्रि लघुश्च नकारो भादि गुरुः पुनरादि लघुर्यः जो गुरु मध्य गतो रल मध्यः सोन्त गुरुः कथितोन्त लघुस्तः अयं श्लोकः वस्तुतः सरलः वर्तते तथा च गुरुलघु व्यवस्थायाम् अयं श्लोकः सर्वमान्यः अस्ति इति अहं विचारयामि प्रायः मह्यं तु बहु रोचते तथा च अहं अनेनैव पद्येन अनेनैव उदाहरणेन सर्वं सूचयामि छात्रान् अपि पाठयामि चेत् मस्त्रिगुरुः अर्थात इसको एक बार हम लोग देख लेते हैं कोई एक यदि छात्र जो है ऑडियो है ना खोल करके वो देना यदि बताएंगे तो अच्छा रहेगा थोड़ा साथ में जानकारी भी मिलती रहेगी मस्त्रि गुरु किमस्ति मस्त्रि गुरु चेत मस्त्रि म मतलब मगणः मस्त्रि मगणः त्रिगुरुः किमस्ति त्रिगुरुः गुरोः चिह्नं किमस्ति ट्रिपल एस है ना तीन गुरु जहां होगा वहां पर मगण होगा मस्त्रि गुरु अर्थात यत्र है ना त्रयः एस भविष्यन्ति तीन जहां एस होंगे वहां पर गुरु होगा मस्त्रि गुरु पुनः किमस्ति मस्त्रि गुरु लघुश्च नकारः तत्रैव अन्वयं कुर्वन्तु यत्र लघुत्रयं चेत् किं भविष्यति गुरु न गणः किं भविष्यति लघु न गणः लघु कः गणः भविष्यति नगन न गणः आम् सम्यक् न गणः नाम यत्र त्रयः नाम आई आङ्ग्लमाध्यमेन उच्चारयामः वदामश्चेत् त्रयः यत्र आई भविष्यन्ति है न सरला रेखा ऋजुः चेत् किं भविष्यति तत्र न गणः पुनः किमस्ति अग्रे भादि गुरुः अर्थं सम्यक्तया अवगच्छन्तु भादि गुरुः ये पूर्वम् अधीतवन्तः तेषां कृते तु सरलम् अस्ति वस्तुतः परञ्च ये नूतनं नाम इदमिदानीमेव कक्षां प्रविष्टवन्तः प्रप्रथमं छन्दशास्त्रे चेत् तेषां कृते कष्टं भवति भादि गुरुः भ आदि गुरुः भ इत्युक्ते भगणः आदि गुरुः नाम यत्र आदि गुरुः नाम आदि गुरुः तथा च लघुद्वयं यत्र भविष्यति चेत् भगणः कः गणः भविष्यति उपरि कुर्वन्तु महोदय न दृश्यते ओ आमां दृश्यते एवं इदानीं भगणः किं भविष्यति भगणः पुनश्च भगण भादि गुरुः जहां पर भ आदि में होगा वहां पर भगण माना जाएगा भगण होगा पुनरादि लघुर्यः इस श्लोक को अच्छी तरह से आप लोगों को रटना है पुनरादि लघुर्यः यदा पुनः आदि लघु भविष्यति है ना चेत् कः गणः भविष्यति नाम आदि लघु चेत् यः पुनः आदि लघुर्यः चेत् यः इत्युक्ते यगणः नाम आदि लघुः यदा भविष्यति आदि लघुः अत्र है ना आदि लघुः यदा भविष्यति चेत्
यगण, जब आदि लघु होगा तब यगण हम उसको बोलेंगे। पुनरादि लघुर्यः, जो गुरु मध्य, जो इत्युक्ते जगणः, जो इत्युक्ते जगणः, नाम जगणः कदा भविष्यति? मध्य गुरुः, कदा? मध्य गुरुः नाम ISI, मध्य गुरुः, यदा मध्य गुरुः भविष्यति चेत् जगणः, न मध्य गुरुः जगणः। पुनः जो गुरु मध्य गतो रल मध्यः, नाम र ल मध्यः, जो गुरु मध्य गतः र ल मध्यः, यदा लघुः मध्ये भविष्यति, लघुः यदा मध्ये भविष्यति चेत् कः गणः भविष्यति? वदन्तु, कः गणः? रगणः। रगणः, रगणः, र ल, र इत्युक्ते रगणः, ल इत्युक्ते लघुः, है ना? किं? लघुः चेत् रगणः, कः गणः? रगणः। हाँ, र ल मध्यः, र ल मध्यः, र इत्युक्ते रगणः, ल इत्युक्ते लघुः, कुत्र भविष्यति? मध्ये भविष्यति, तदा एव रगणः भविष्यति। नाम रगणः यदा वदामः चेत् मध्ये लघुः, न मध्ये लघुः इत्युक्ते तत्र आदौ तथा च अन्तिमे गुरुः, आदौ तथा च अन्तिमे गुरुः, मध्ये लघुः, तदा कः गणः? रगणः, रगण होगा। उसके बाद रल मध्यः सोंत गुरुः, स्पष्ट है एकदम, सोंत गुरुः, सोंत गुरुः, सोंत गुरुः, सगणः, अंत गुरुः, अंतिमे यदा गुरुः भविष्यति, अंतिमे गुरुः नाम आदौ, आदौ द्वे सरले रेखे भविष्यतः, द्वे सरले रेखे भविष्यतः, तदा एव अंतिमे गुरुः भविष्यति खलु, है ना? इति सामान्यं, सामान्यः नियमः एषः, है ना? नाम यदा नाम किञ्चित् दक्षिणपार्श्वे, हाँ, दक्षिणपार्श्वे दृश्यते, हाँ, अस्तु, पश्यामः। नो चेत् मोबाइल माध्यमेन पाठयामश्चेत् बैक कैमरा कृत्वा पाठयितुं शक्यते, है ना? बैक कैमरा करके दिखा सकते हैं, उसमें स्पष्ट दिखेगा। देखते हैं कल से मोबाइल से न होगा तो, हाँ, लेकिन उल्टा दिखाई देगा ना। हाँ, ठीक है, कोई बात नहीं, अस्तु। तेत् सगणः सोंत गुरुः, यदा अंतिमे गुरुः भविष्यति चेत् सगणः सोंत गुरुः, कथितोऽन्त लघुस्तः, कथितोऽन्त लघुस्तः, तः कः गणः? अंत लघुः, अंत लघुः यदा भविष्यति चेत् कः गणः? तगणः, तगणः, नाम 1 2 3 4 5 6 7 8, अष्टौ गणाः। छन्दस्शास्त्रे नाम रामायण महाभारते ये श्लोकाः सन्ति, रामायणम् आदिकाव्यम् अस्माकं, ये यानि पद्यानि सन्ति, ये श्लोकाः सन्ति, ते सर्वे तथा च अद्यावधि इदानीं पर्यन्तं ये यानि पद्यानि कविभिः रच्यन्ते तानि सर्वाणि अत्रैव समाहितानि भवन्ति। नाम 8 गणे एव, 8 गण में ही सारे पद्य समाहित होते हैं, बस छंदों के नाम अलग अलग हैं। कहीं पर इंद्रवज्र है, कहीं उपेंद्र वज्र है, कहीं श्रद्धरा है, कहीं शिखरणी है, कहीं मालिनी है, कहीं पृथ्वी है, बहुत सारे छंद हैं, है ना? उनको हम कुछ जो देखेंगे 7 दिन में, कुछ छंदों को। तो इस प्रकार से आप लोगों को इसका अभ्यास करना है। पीडीएफ में जो दिया है, थोड़ा इसको अभ्यास करेंगे तो अच्छा रहेगा। उच्चारण सरल है, इसमें भी मस्त्रि गुरुस्त्रि लघुश्च नकारो
भादि गुरु पुनरादि लघुर्यः जो गुरु मध्य गतोरल मध्यः सोंत गुरु कथितोंत लघुस्तः। इस प्रकार से इसका उच्चारण करके कंठस्थ करने का प्रयास करेंगे। और इसमें 8 गण, क्योंकि इन्हीं में सारा छंद शास्त्र समाहित है। फिर यति की व्यवस्था दी हुई है। यति जो है ना, प्रत्येक छंद की प्रायः तो पादांत में, प्रायः श्लोकों में, मतलब सामान्य नियम ये मान सकते हैं कि पादांते यति है ना, पादे यति ऐसा करके मिलता है ना उदाहरणों में। तो पादांते यति मतलब के पठामि संस्कृतम नित्यम ऐसा बोलेंगे ना, रामाय राम भद्राय ऐसे करके जब बोलेंगे तो एक चरण जो पूरा हुआ उसके अंतिम में यति होती है। परंतु जो बड़े छंद हैं, जैसे जो श्रद्धरा है, शिखरिणी है, मालिनी है, इन सब की यति के बारे में अलग अलग वो संख्या दिखाया गया है। कहीं अश्व, कहीं हय है ना, इसमें कहीं अब्धि, जलधि, इस प्रकार से दिया है। जब उन छंदों को हम पढ़ेंगे तो वहां पर देखेंगे, है ना। फिर छंद शास्त्र 3 प्रकार के होते हैं, है ना, मतलब छंद के 3 भेद होते हैं वस्तुतः। दो, सबसे पहले तो है ना वृत्त और जाति नाम से 2 भेद माने गए हैं। उसके बाद समवृत्त, अर्ध समवृत्त और विषम वृत्त, है ना। तो सामान्य नियम है, पद्य लिखा हुआ है, इसमें श्लोक लिखा हुआ है, ये उसका है, क्या नाम है, वृत्त रत्नाकर का। जो छंद शास्त्र पढ़ रहे हैं उनको वृत्त रत्नाकर की पुस्तक अवश्य रखना चाहिए, है ना। वृत्त रत्नाकर, छंदो मंजरी, और एक और आता है सुवृत्त तिलक करके कुछ है ना। लेकिन इसमें ज्यादा मतलब सरल तरीके से अच्छे तरह से समझाया है। केदार भट्ट का वृत्त रत्नाकर है, बहुत महत्वपूर्ण पुस्तक है। चेत पुनः समवृत्तस्य लक्षणम् अत्र लिखितं वर्तते। अंघ्रयो यस्य चत्वारस्तुल्य लक्षण लक्षिताः तच्छन्दशास्त्र तत्त्वज्ञा समं वृत्तं प्रचक्षते। यस्य पद्यस्य चत्वारः अपि पादाः तुल्य लक्षणेन लक्षिताः भवन्ति तच्छन्दः छन्दशास्त्र तत्त्वज्ञाः समं वृत्तं वदन्ति। नाम जहां पर चारों चरण है ना एक प्रकार से तुल्य हो, बराबर हो, है ना, मतलब कि सभी में समान अक्षर हो, समान वर्ण हो, उसको समवृत्त कहते हैं। ज्यादातर हम लोग समवृत्त ही पढ़ते हैं, कुछ ही अर्ध समवृत्त होंगे। अर्ध समवृत्त क्या है? प्रथमांग्र समो यस्य तृतीयश्चरणो भवेत् तृतीयस्तुर्यवत् वृत्तं तदर्ध सममुच्यते। अर्थात यस्य पद्यस्य प्रथम पादेन समानः तृतीयः पादः भवेत् अपि च द्वितीय पादौ है ना द्वितीय पादवच्च चतुर्थः पादः भवेत् अर्धसम, आधा आधा। नाम प्रथम पाद तृतीय पादः, प्रथम पादेन सह तृतीयः पादः, द्वितीय पादेन सह चतुर्थः पादः समत्वं यत्र भजते तत्र अर्धसमवृत्तं भवति। अर्धसम संज्ञा है, एक नाम है ना। पुनः विषम वृत्तम यस्य पद्यस्य चतुर्षु अपि पादेषु, नाम चारों चरणों में भिन्न भिन्न अक्षर होंगे। नाम एक में 10 है, प्रथम चरण में यदि 10 अक्षर हैं तो द्वितीय चरण में 11-12 होंगे, तृतीय में 13 होंगे, चतुर्थ में 14-15 होंगे। इस तरह से प्रत्येक चरण में है ना क्रमशः संख्या भिन्न भिन्न होगी। तो क्या होगा वहां पर दूसरा ये विषम वृत्त हो जाएगा। नाम चतुर्षु अपु पादेषु विषमत्वं भवति, नाम समत्वं नास्ति, तदा विषम वृत्तम उच्यते। विषम वृत्तम भवति तत्र तस्य संज्ञा विषम वृत्ते अंतर्भूता भवति। प्रायः अस्माभिः यानि छन्दांसि अत्र पठ्यन्ते चेत् तत्र प्रायः अधिकाधिकं सम वृत्तानि एव भविष्यन्ति, सम छन्दांसि एव भविष्यन्ति चेत। और एक श्लोक में 4 चरण होते हैं, वह चाहे किसी भी छंद का श्लोक हो, है ना, उस श्लोक में पद्य में 4 चरण होते, 4 पाद में एक श्लोक एक पद्य डिवाइड होता है, विभाजित होता है। तो ये आपको माइंड में सेटअप बनाना है कि प्रत्येकमपि पद्यम है ना, प्रत्येकमपि पद्यम
प्रत्येकमपि श्लोकः है ना, वो तत्र चत्वारि चरणानि तथा च चतुर्षु पादेषु विभक्तः भवति। तत्र यदा छन्दांसि नाम लक्षणं यदा पठामः तदा बोधयामः, तत्र उदाहरणत्वेन उदाहरणानि यदा पठामः वयं तदा बोधयामः चेत् अद्य तु वस्तुतः समयः न्यूनः आसीत्, अतएव केवलं प्रास्ताविकमेव। पुनः श्वः वयं अनुष्टुप् छन्दसां अनुष्टुप् छन्दः, तत्र अनुष्टुप् पुनः इन्द्रवज्र उपेन्द्रवज्र इत्यादिकं पश्यामः, कुत्र पर्यन्तं गच्छामः, तथा च लय स्वर इत्यादिकं तत्र पठामः। किं किं पठितुं शक्यते अस्मिन् काले नाम यथा। तथा च अहं बहु विद्वान् नास्मि इति मा चिन्तयन्तु भवन्तः। मैं बहुत ज्यादा छंद शास्त्र का बहुत बड़ा विद्वान नहीं हूँ, आपके जैसे ही मैं भी छात्र हूँ। जहाँ गलती होगी वहां पर समझा दीजिए, वहां पर बता दीजिए, वहां पर टेक्स्ट मैसेज कर दीजिए, क्योंकि मैं भी बहुत बड़ा विद्वान नहीं हूँ, मैं भी पढ़ ही रहा हूँ अभी, है ना, आपके जैसे छात्र ही हूँ मैं भी। तो जहाँ गलती होगी, जहाँ थोड़ा लगेगा कि हाँ यहाँ ठीक नहीं बता रहे हैं सर, है ना, वहां पर आप लोग थोड़ा समझाएंगे, हमें भी बताएंगे कि ठीक से बताऊंगा मैं भी। तो आज प्रायः समय हो गया है, जो समय निर्धारित किया गया है समय का अतिक्रमण नहीं करना चाहिए। अतएव अत्रैव अद्य विरमामः। स्वः अनुष्टुप् तथा च यावत् भविष्यति एकघण्टात्मके काले चेत् पश्यामः यथाशक्तिं यथा समयं। तथा च भवन् आप लोग कॉपी पेन लेकर के बैठिए। जो जो आप लोगों को दिया गया है कि क्या नाम है पीडीएफ में, जो लास्ट में जो 2 पेज है, लास्ट के जो 3 पेज हैं अंतिम, सबसे पहले गुरु लघु व्यवस्था, फिर चिन्ह विचार, फिर क्या नाम है ये जो चिन्ह विचार है मस्त्री गुरु स्त्री लघुश्चनकारो, ये श्लोक है। और उसके बाद है समवृत्त विषम वृत्त अर्ध संवृत्त। इतना तो सामान्य है, ये तो 1 घंटे में आप लोग रट सकते हैं। यदि रट लेंगे तो बहुत अच्छा है, नहीं तो देखिए कैसे व्यवस्था बना सकते हैं। बहुत अच्छा होगा यदि रट, क्योंकि प्रायः परीक्षाओं में ये छंद जो है पूछे जाते हैं। आजकल जितनी भी कॉम्पिटिटिव एग्जाम हो रहे हैं उन सब में छंद के बारे में पूछता है। उन्हीं छंदों को हम मुख्य रूप से कवर करेंगे जो टीजीटी पीजीटी आदि परीक्षाओं में पूछे जाते हैं। 20-25 छंद हैं ऐसे मुख्य, उन्हीं को कवर करेंगे। अस्तु चेत् यदि प्रश्नाः सन्ति चेत् एकं वा द्वयं, है ना, यदि कोई 1 या 2 प्रश्न पूछना चाहते हैं, कुछ चिंतन करना चाहते हैं, बात करना चाहते हैं, तो आप लोग बोल सकते हैं। किमपि कोऽपि प्रश्नः अस्ति वा, जिज्ञासा अस्ति वा, सर्वा जिज्ञासा विनष्टा नास्ति, प्रश्नाः न सन्ति। जिज्ञासा तु भविष्यति, अद्य केवलं प्रस्तावना एव तावत् अग्रे भविष्यति। हाँ अस्तु अस्तु चेत् श्वः एकं वारं पश्यामः, यथामतिं जिज्ञासा छन्दशास्त्रं तावत् सरलं नास्ति, जिज्ञासा तु अवश्यमेव भविष्यति। अस्तु अस्तु धन्यवादः। अस्तु हाँ चेत् आचार्याः अपूर्व महोदयाः, मञ्जु महोदयाः चेत् सन्ति वा? बहु सम्यक्। तर्हि धन्यवादः। श्वः पुनः मेलिष्यामः। शान्तिमन्त्रेण समापयामः। हाँ हाँ शान्तिमन्त्रेण समापयामः। कोऽपि अन्यः शान्तिमन्त्रं वदेत्? प्रिया, पूर्णिमा? अहं वक्तुम् इच्छामि। हाँ वदतु प्रियङ्के। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः। अस्तु श्वः मिलामः। अभ्यासं कुर्वन्तु। महोदय धन्यवादः। शुभरात्रि। सः समये अत्र आगच्छन्तु। समयेन आगच्छन्तु। अस्तु तर्हि शुभरात्रिः। अस्तु महोदय।